अथ द्वितीयः सर्गः। ततः परिषदम् सर्वामामन्त्र्य वसुधाधिपः हितमुद्धर्षणम् चैवमुवाच प्रथितम् वचः। दुन्दुभिः स्वरकल्पेन गम्भीरेणानुनादिना स्वरेण महता राजा जीमूत इव नादयन्। राजलक्षणयुक्तेन कान्तेनानुपमेन च उवाच रसयुक्तेन स्वरेण नृपतिर्नृपान्। विदितम् भवतामेतद्यथा मे राज्यमुत्तमम् पूर्वकैर्मम राजेन्द्रैः सुतवत्परिपालितम्। सोऽहमिक्ष्वाकुभिः सर्वैर्नरेन्द्रैः प्रतिपालितम्। श्रेयसा योक्तुमिच्छामि सुखार्हमखिलम् जगत्। मयाप्याचरितम् पूर्वैः पन्थानमनुगच्छता प्रजा नित्यमनिन्द्रेण यथा शक्त्यभिरक्षिताः। इदम् शरीरम् कृत्स्नस्य लोकस्य चरता हितम् पाण्डुरस्यातपत्रस्य छायायाम् जरितम् मया। प्राप्य वर्षसहस्राणि बहून्यायूंषि जीवतः जीर्णस्यास्य शरीरस्य विश्रान्तिमभिरोचये। राजप्रभावजुष्टाम् च दुर्वहामजितेन्द्रियैः परिश्रान्तोऽस्मि लोकस्य गुर्वीम् धर्मधुरम् वहन्। सोऽहम् विश्राममिच्छामि पुत्रम् कृत्वा प्रजाहिते। सन्निकृष्टानि मान् सर्वाननुमान्यद्विजर्षभान् अनुजातो हि माम् सर्वैर्गुणैः श्रेष्ठो ममात्मजः। पुरन्दरसमो वीर्ये रामः परपुरञ्जयः तम् चन्द्रमिव पुष्येण युक्तम् धर्मभृताम् वरम्। यौवराज्येन योक्तास्मि प्रातः पुरुषपुङ्गवम् अनुरूपः स वो नाथो लक्ष्मीवान् लक्ष्मणाग्रजः। त्रैलोक्यमपि नाथेन येन स्यान्नाथवत्तरम् अनेन श्रेयसा सद्यः संयोक्ष्येऽहमिमाम् महीम्। गतक्लेशो भविष्यामि सुते तस्मिन्निवेश्य वै यदिदम् मेऽनुरूपार्थम् मया साधु सुमन्त्रितम्। भवन्तो मेऽनुमन्यन्ताम् कथम् वा करवाण्यहम् यद्यप्येषा मम प्रीतिर्हितमन्यद्विचिन्त्यताम्। अन्या मध्यस्थचिन्ता तु विमर्दाभ्यधिकोदया इति ब्रुवन्तम् मुदिताः प्रत्यनन्दन् नृपानृपम्। वृष्टिमन्तम् महामेघम् नर्दन्त इव बर्हिणः स्निग्धोऽनुनादः सञ्जज्ञे ततो हर्षसमीरितः। जनौघोद्घुष्टसन्नादो मेदिनीम् कम्पयन्निव तस्य धर्मार्थविदुषो भावमाज्ञाय सर्वशः। ब्राह्मणा बलमुख्याश्च पौरजानपदैः सह समेत्यते मन्त्रयुतम् समतागतबुद्धयः। ऊचुश्च मनसा ज्ञात्वा वृद्धम् दशरथम् नृपम् अनेकवर्षसाहस्रो वृद्धस्त्वमसि पार्थिव। सह रामम् युवराजानमभिषिञ्च स्वपार्थिवम्। इच्छामो हि महाबाहुम् रघुवीरम् महाबलम् गजेन महता यान्तम् रामम् छत्रावृताननम्। इति तद्वचनम् श्रुत्वा राजा तेषाम् मनः प्रियम् अजानन्निव जिज्ञासुरिदम् वचनमब्रवीत्। श्रुत्वैतद्वचनम् यन्मे राघवम् पतिमिच्छथ राजानः संशयोऽयम् मे तदिदम् ब्रूत तत्त्वतः। कथम् नु मयि धर्मेण पृथिवीमनुशासति भवन्तो द्रष्टुमिच्छन्ति युवराजम् महाबलम्। ते तमूचुर्महात्मानः पौरजानपदैः सह बहवो नृपकल्याणगुणाः सन्ति सुतस्य ते। गुणान् गुणवतो देवदेवकल्पस्य धीमतः प्रियानानन्दनान् कृत्स्नान् प्रवक्ष्यामोद्यतान् शृणु। दिव्यैर्गुणैः शक्रसमो रामः सत्यपराक्रमः इक्ष्वाकुभ्योऽपि सर्वेभ्यो ह्यतिरिक्तो विशाम्पते। रामः सत्पुरुषो लोके सत्यः सत्यपरायणः साक्षाद्रामाद्विनिर्वृत्तो धर्मश्चापि श्रियासः। प्रजासुखत्वे चन्द्रस्य वसुधायाः क्षमागुणैः बुद्ध्या बृहस्पतेस्तुल्यो वीर्ये साक्षाच्छचीपतेः। धर्मज्ञः सत्यसन्धश्च शीलवाननसूयकः
क्षान्तः सान्त्वयिताश्लक्ष्मः कृतज्ञो विजितेन्द्रियः मृदुश्च स्थिरचित्तश्च सदा भव्यो न सूयकः प्रियवादी च भूतानाम् सत्यवादी च राघवः बहुश्रुतानाम् वृद्धानाम् ब्राह्मणानामुपासिता तेनास्येहातुला कीर्तिर्यशस्तेजश्च वर्धते देवासुरमनुष्याणाम् सर्वास्त्रेषु विशारदः सम्यग्विद्याव्रतस्नातो यथा वत्साङ्गवेदवित् गान्धर्वे च भुवि श्रेष्ठो बभूव भरताग्रजः कल्याणाभिजनः साधुरदीनात्मा महामतिः द्विजैरभिविनीतश्च श्रेष्ठैर्धर्मार्थनैपुणैः यदा व्रजति सङ्ग्रामम् ग्रामार्थे नगरस्य वा गत्वा सौमित्रसहितो नाविजित्य निवर्तते सङ्ग्रामात् पुनरागत्य कुञ्जरेण रथेन वा पौरान् स्वजनवन्नित्यम् कुशलम् परिपृच्छति पुत्रेष्वग्निषु दारेषु प्रेष्य शिष्यगणेषु च निखिलेनानुपूर्व्या च पिता पुत्रानि वौरसान् शुश्रूषन्ते च वः शिष्याः कच्चिद्वर्मसुदंशिताः इति वः पुरुषव्याघ्रः सदा रामोऽभिभाषते व्यसनेषु मनुष्याणाम् भृशम् भवति दुःखितः उत्सवेषु च सर्वेषु पितेव परितुष्यति सत्यवादी महेश्वासो वृद्धसेवी जितेन्द्रियः स्मितपूर्वाभिभाषी च धर्मम् सर्वात्मनाश्रितः सम्यग्योक्ता श्रेयसाम् च न विगृह्य कथारुचिः उत्तरोत्तरयुक्तौ च वक्ता वाचस्पतिर्यथा शुभ्रूरायतताम् राक्षः साक्षाद्विष्णुरिव स्वयम् रामो लोकाभिरामोऽयम् शौर्यवीर्यपराक्रमैः प्रजापालनसंयुक्तो नरागोपहतेन्द्रियः शक्तस्त्रैलोक्यमप्येष भोक्तुम् किन्नु महीमिमाम् नास्य क्रोधः प्रसादश्च निरर्थोऽस्ति कदाचन हन्त्येष नियमाद्वध्यानवध्येषु न कुप्यति युनक्त्यर्थैः प्रहृष्टश्च तमसौ यत्र तुष्यति दान्तैः सर्वप्रजाकान्तैः प्रीतिसञ्जननैर्नृणाम् गुणैर्विरोचते रामो दीप्तः सूर्य इवांशुभिः तमेवम् गुणसम्पन्नम् रामम् सत्यपराक्रमम् लोकपालोपमम् नाथमकामयत मेदिनी मत्सः श्रेयसि जातस्ते दिष्ट्यासौ तव राघवः दिष्ट्या पुत्रगुणैर्युक्तो मारीच इव कश्यपः बलमारोग्यमायुश्च रामस्य विदितात्मनः देवासुरमनुष्येषु सगन्धर्वोरगेषु च आशंसते जनः सर्वो राष्ट्रे पुरवरे तथा आभ्यन्तरश्च बाह्यश्च पौरजानपदो जनः श्रियो वृद्धास्तरुण्यश्च सायम् प्रातः समाहिताः सर्वा देवान्नमस्यन्ति रामस्यार्थे मनस्विनः तेषाम् तद्याचितम् देव त्वत्प्रसादात् समृध्यताम् राममिन्दीवरश्यामम् सर्वशत्रुनिबर्हणम् पश्यामो यौवराज्यस्थम् तव राजोत्तमात्मजम् तम् देवदेवोपममात्मजम् ते सर्वस्य लोकस्य हिते निविष्टम् हिताय नः क्षिप्रमुदारजुष्टम् मुदाभिषेक्त्वम् वरदत्वमर्हसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 2. सर्गः।